ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परिषते दुर्गाणि विश्वा नावेव सिन्धुम् अतिदुरिता चग्निः तामग्निवर्णां तपसां ज्वलन्तीं वैरोचिनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः उश्च पृथ्वी बहुलानभुर्वी भवा तोकायतनयाय संयोः विश्वानि नो दुर्गाः जातवेदः सिन्धुन्ननावादुरितातिपर्षि अग्ने अत्रिभन्मनसा गृणानो अस्माकं भोज्यभिता तनूनां पृतनाचितगं सहमानमुग्रमग्निगं हुवेम परमत्सदस्तात् स नः परिषतति दुर्गाणि विश्वा श्यामदेवो अतिदुरिता चग्निः प्रत्नोषि कमेढ्यो अध्वरेषु सनाच होतानव्यसस्ये स्वां चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयजो निषक्तं तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमविसंवसानो वैष्णवीं लोकहिमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्। ॐ शान्तिः शान्तिः